आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। हन् धातोः लुट् लकारे रूपाणि। लुट् हन् ति तिप् लुटः प्रथमस्य डारौरसः हन् डा शतासी लृलुटोः हन् तास् डा डित्वसामर्थ्यात् अभस्यापि टेर्लोपः हन्ता। अधुना किं भवेत्? सन्धिकार्यं किञ्चित् भवति वा अत्र? नश्चापदान्तस्य झलि इति नकारस्य अनुस्वारादेशः। अनुस्वारस्य ययि परसवर्णः इति अनुस्वारस्य भूयोपि नकारादेशो भवति। तस्मात् हन्ता इति रूपम्। हन्ता हन्तारौ हन्तारः हन्तासि हन्तास्थः हन्तास्थ हन्तास्मि हन्तास्वः हन्तास्मः इति लुट् लृट् लकारः। हन् स्या ति इति भवेत्। तत्र स्या इत्यत्र हन् धातुः अनिट् एका च उपदेशे अनुदात्तादिति हन् धातुः अनिट्। किन्तु ऋद्धनोः स्ये इति सूत्रं वर्तते। ऋद्धनोः स्ये किं पठतु सूत्रम्? ऋद्धनोः स्ये हन्तेश्च स्यः इत् स्यः स्यस्य इत् ऋद्धनोः स्ये इति हन् धातोः परस्य स्य इत्यस्य इट् आगमो भवति। अत्र आदौ इट् प्राप्तः आर्धधातुकस्य द्वलादेः इति इट् प्राप्तः। किन्तु तस्य अपवादः एका च उपदेशेनुदात्तादिति तस्यापि अपवादः ऋद्धनोः स्येत्। हनिष्यति हनिष्यतः हनिष्यन्ति हनिष्यसि हनिष्यथः हनिष्यथ हनिष्यामि हनिष्यावः हनिष्यामः इति रूपाणि। लोट हन् लोट हन् लोटः स्थाने तिप् आदेशः। एरुः इति सूत्रं वर्तते। हन् ति इकारस्य स्थाने उकारादेशः एरुः।
लोटः सार्वधातुकत्वात् कर्तरि शप् इति शप् हन् शप् तु अधिप्रभृतिभ्यः शपः इति शपः लुक् हन्तु हन्तु अत्र नश्चापदान्तस्य झलीत्यनुस्वारः अनुस्वारस्य यै परसवर्णः इति हन्तु इति रूपम् हन्तु इति अधुना यदि लोट् आशिषि अर्थे वर्तते तदा किं भवेत् हन् तु इत्यस्ति किन्तु लोट् अत्र आशिष्यर्थे वर्तते आशिषि लोट् विहितं वा न वा आशिषि अपि लोट् विहितं वर्तते लोट् विहितो वर्तते आशिषि अर्थे लोट् वर्तते चेत् किं भवेत् तुह्योस्तातङ्गाशिष्यन्यतरस्याम् इति अन्यतरस्याम् एकस्मिन् पक्षे विकल्पेन तु इत्यस्य स्थाने तातङ् आदेशो भवति एकं रूपं तु एवमेव हन्तु इत्येव विकल्पेन तुह्योः तु इत्यस्य स्थाने हि इत्यस्य स्थाने च तातङ् आदेशो भवति हन् तातङ् इत्यत्र तात् इत्येव वर्तते अङ् इति अनुबन्धः नकारः अकारश्च तातङ् इत्यस्य ङित्वात् किं भवेत् अत्र सार्वधातुकत्वात् शप् शब्लुक् एतत् सर्वं तु अभवत् अस्य ङित्वं वर्तते किं सूत्रं भवेत् अत्र झलादि किङित् वर्तते अनुदात्तोपदेश वनतितनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति अनुनासिकस्य नकारस्य लोपो भवति नकारस्य लोपः हतात् इति भवेत् हन्तु हतात् हन्तु हतात् इति एकवचनं हन्तु हतात् द्विवचने किं भवेत् ताम् ताम् इत्यस्य ङित्वं वर्तते सार्वधातुकमपित् इति ङित्वं वर्तते तस्य तस्मात् तत्रापि नकारस्य लोपो भवति अनुदात्तोपदेश वनतितनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति तत्रापि नकारस्य लोपः हतात् हताम् इति भवेत् हताम् हन्तु हतात् इति एकवचनं हताम् इति द्विवचनं हताम् बहुवचने किं भवेत् द्विवचने हताम् इति बहुवचने किं भवेत् हन् झि एरुः इति उकारादेशः हन् झु इति भवेत् झकारस्य स्थाने झोन्तः इति हन् अन्तु इति भवेत् अस्यापि ङित्वं वर्तते सार्वधातुकमपित् इति ङित्वं वर्तते अजादिः ङित् प्रत्ययः गमहन जनखनघसां लोपः कङित्यनङि इति अस्य हन् इत्यस्य उपधायाः लोपो भवेत्
गमहन जनघनघसां लोपः कङित्यनङि इति हन् इत्यस्य उपधायाः अकारस्य लोपो भवति। अत्र नकारस्य लोपो न भवति, उपधालोपः। कुत्र कस्य लोपो भवति इति ज्ञातव्यम्। हकारः नकारः उपधालोपः। अन्तु अधुना किं प्रवर्तते? हकारः नकारः। हो हन्तेर्ण्यणिन्नेषु इति हकारस्य कुत्वं भवति। हो हन्तेर्ण्यणिन्नेषु हकारस्य कुत्वं नाम घकारादेशो भवति। घ्नन्तु हन्तु हतात् हतां घ्नन्तु। पुरुषार्थं किञ्चित् वक्तव्यं वर्तते तत्र। अस्तु, तस्मात् पूर्वम् इमं सूत्रं पश्यामः। हन्तेर्जः हन्तेः इति षष्ठ्यन्तं। हन्ति नाम हन् ष्टिप् ष्टिप् निर्देशः। हन् धातुः इत्यर्थः। इक्ष्टिपौ धातुनिर्देशे हन्तेः जः। नंबर 36. ओके। हौ अंगस्य एतावत् पर्याप्तमिति मन्ये। स्थाने जः। अत्र जः नाम जकारः अकारश्च। अत्र अकारः उच्चारणार्थो न भवति। अत्र वर्णद्वयं वर्तते। द्वयोर्वर्णयोः समुदायः ज इति, जकारस्य अकारस्य च। कदाचित् ज इति जकारः एव गृह्यते, किन्तु अत्र तथा नास्ति। अत्र जकारश्च अकारश्च। कदाचित् अकारः उच्चारणार्थो वर्तते, यथा हकारादिष्वकार उच्चारणार्थः इत्यस्माभिर्दृष्टः। कुत्र? ऐवुण्ण माहेश्वरसूत्रेषु हयवरट् लण् एतेषु हकारादिषु अकारः यः वर्तते सः उच्चारणार्थो वर्तते इति। किन्तु अत्र तथा नास्ति। जकारः अकारश्च गृह्यते। जः आदेशः। हौ परे। हौ नाम हि। हि इत्यस्य सप्तम्यन्तम्। परे हन्तेः अंगस्य स्थाने अंगस्य इत्यवगन्तव्यम्। हन्तेः नाम हन् धातोः स्थाने ज इति आदेशो भवति। कदा? हौ परे। हि यदा हि इत्ययं परे वर्तते तदा हन् धातोः हन् इत्यस्य अंगस्य स्थाने ज इति आदेशो भवति इति। हौ परे हन् इत्यस्य हन् धातोः जकारादेशः
ज आदेशो भवति, न जकारादेशः, ज आदेशो भवति। जकार नाम एकः एव वर्णः, अत्र तथा न। ज अत्र ज इत्यस्य अनेकाल्त्वात् सर्वादेशः, अनेकाल्शित् सर्वस्य। यदि ज नाम जकारः एव तदा अलोन्त्यस्य इति अन्त्यस्यैव स्थाने आदेशः स्यात्, किन्तु तथा नास्ति। ज इत्यस्य अनेकाल्त्वात् सर्वस्यापि हन् इत्यस्य स्थाने आदेशो भवति। किं भवति? सि इत्यस्य स्थाने हि आदेशो भवति। हन् हि। सेर्ह्यपि च इति सूत्रं वर्तते। सेर्ह्यपि च इति सि इत्यस्य स्थाने हि। अधुना किं भवेत्? हन्तेर्जः, हौ परे, ज हि इति भवति। अधुना किञ्चित् चिन्तनीयं वर्तते अत्र। अतो हेः इति सूत्रम् अस्ति। अतो हेः किम्? अतो हेः पठतु। भूधातौ अस्माभिः दृष्टम्। अतः परस्य हेः लुक्। अतः परस्य हेः लुक्। अतः नाम अकारान्तादङ्गात् परस्य हेः लुक् इति अत्र हि इत्यस्य लुक् प्राप्तः। अतो हेः इति हि इत्यस्य लुक् प्राप्तः। लुक् प्राप्तः, लुक् भवति इति नोक्तं मया, लुक् प्राप्तः। अत्र अकारान्तः अकारान्तम् अङ्गं वर्तते, तस्मात् परः हि। किन्तु यदि लुक् भवति तर्हि अनिष्टं रूपं प्राप्येत, जा इति। किन्तु जा इति अस्माभिर्नेष्टम्। अस्माकमिष्टं किमिति चेत् जहि इति। तदर्थं पाणिनिना काचित् व्यवस्था कृता। अस्य संख्या का? हन्तेर्जः इत्यस्य अस्य संख्या 64105। अधुना अष्टाध्यायीं पश्यतु। तत्र द्वाविंशं सूत्रं पठतु। द्वाविंशं सूत्रम् असिद्धवदत्राभात् इति सूत्रं वर्तते। 22 असिद्धवदत्राभात् इत्यस्ति। असिद्धवदत्राभात् इति सूत्रम् अस्ति। इदम् अधिकारसूत्रम्। इतः आरभ्य तत्र तत्र 29,100 सूत्रं पठतु। 29,100तमं सूत्रं भस्य इत्यस्ति। भस्य इति अधिकारसूत्रम्।
भस्य इत्यस्य अधिकारः तस्य अवधिः का? तस्य अवधिः तत्र पादसमाप्तेः आपादसमाप्तेः तस्य अधिकारो वर्तते। आपादसमाप्तेः भस्य इत्यस्य अधिकारो वर्तते। तस्मात् भस्य अधिकारस्य समाप्तिः कुत्र भवति? ऋत्व्यवास्या इत्येतत् सूत्रं वर्तते खलु पादसमाप्तौ। पादस्य यत् अन्तिमं सूत्रं वर्तते तावत्पर्यन्तं भस्य इति अधिकारो वर्तते। तस्मात् एतस्मात् सूत्रादारभ्य तमात् सूत्रादारभ्य भस्य अधिकारस्य समाप्तिं यावत् नाम पादसमाप्तिं यावत् कानिचन कार्याणि विहितानि वर्तन्ते। एतेषु सूत्रेषु कानिचन कार्याणि विहितानि वर्तन्ते। एकस्मिन् सूत्रे एकेन सूत्रेण एकं कार्यं विधीयते। अत्र सूत्रं कार्यम् इत्युभयं वर्तते। सूत्रं नाम तत्र सूत्रमेव, सूत्रे यद् लिखितं तदेव सूत्रं, पुस्तके यद् लिखितं तत् सूत्रं। सूत्रं नाम पदानां कश्चन समूहः। किन्तु सूत्रेण यद् विहितं तत् कार्यम् इत्युच्यते। सूत्रेण यद् विहितं तत् कार्यम् इत्युच्यते। सूत्रं कदाचित् शास्त्रम् इत्यप्युच्यते। व्याकरणशास्त्रे सूत्रमेव कदाचित् शास्त्रम् इत्यपि कथ्यते। सूत्रं वा शास्त्रं वा। सूत्रेण यद् विधीयते तत् कार्यम् इत्युच्यते। क्वचित् कार्यं नाम क्वचित् लोपः स्यात्, क्वचित् लुक् स्यात्, क्वचित् प्रत्ययः स्यात्, क्वचित् आदेशः स्यात्। एतत् सर्वं कार्यम्। कदाचित् पाणिनिना शास्त्रासिद्धिः उक्तः। पूर्वमस्माभिर्दृष्टं पूर्वत्रासिद्धम् इति। तत्रापि असिद्धं नाम किञ्चिदासीत्, असिद्धिः। तत्र या असिद्धिरुक्ता सा शास्त्रासिद्धिरासीत्। पूर्वत्रासिद्धम् इत्यत्र शास्त्रासिद्धिः उक्ता वर्तते। तत्र कुत्रास्ति? अष्टमाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं, द्वितीयपादस्य प्रथमं सूत्रं। तत्र पूर्वं शास्त्रं प्रति परं शास्त्रम् असिद्धम् इति शास्त्रासिद्धिः तत्र उपदिष्टा वर्तते। किन्तु अत्रापि काचन असिद्धिरुपदिश्यते। किन्तु इयम् असिद्धिः शास्त्रासिद्धिर्न भवति। इयम् असिद्धिर्या वर्तते सा कार्यासिद्धिः। एकेन सूत्रेण यत् कार्यम् उपदिश्यते तत् कार्यम् अन्यं सूत्रं प्रति अन्येन सूत्रेण यत् कार्यम् उपदिश्यते तं प्रति असिद्धं भवति इति अवगम्यते खलु। अत्र असिद्धवदत्राभादित्यारभ्य इदं सूत्रम् आरभ्य आपादसमाप्तेः यानि कार्याणि विहितानि वर्तन्ते तानि सर्वाण्यपि कार्याणि तेषां काचित् संज्ञा क्रियते। पाणिनिना नोक्तं किन्तु अस्माभिः काचित् तेषां संज्ञा क्रियते। आभीयम् इति।
आभीयम् अत्र सावधानेन श्रोतव्यं। सूत्रं किञ्चित् क्लिष्टतरं वर्तते। आभीयम् आभीयं नाम आभीयं नाम किम्? येषु सूत्रेषु एतैः सूत्रैः नाम असिद्धवदत्राभादित्यारभ्य पादसमाप्तिं यावत् यानि सूत्राणि वर्तन्ते तैः सूत्रैः यानि कार्याणि विहितानि तानि आभीयम् इति कथ्यते। यथा अस्माभिर्दृष्टम् अतो हेः इति सूत्रेण यत् कार्यं विहितं हेः लुक् तदपि आभीयं भवति। कथम्? एतेषु एव सूत्रेषु वर्तते, एतस्मिन्नेव प्रकरणे वर्तते। आभीयम् अतो हेः इत्यनेन सूत्रेण विहितं कार्यम् आभीयम्। हन्तेर्जः इति सूत्रेण विहितं कार्यं हन् धातोः स्थाने ज आदेशः अपि आभीयम्। अवगम्यते खलु? एतैः सूत्रैः यानि कार्याणि विहितानि तानि कार्याणि तेषां प्रत्येकानां संज्ञा वर्तते आभीयम् इति। येषु आभीयेषु कार्येषु यदि समानविषयकम् एकं कार्यं वर्तते, समानविषयकम् एकं कार्यं वर्तते चेत् तं प्रति समानविषयकम् अपरम् आभीयं कार्यम् असिद्धं भवति इति सूत्रस्य अर्थः। समानविषयकम् एकम् आभीयं वर्तते, आभीयम् एकम्। एकम् आभीयं प्रति अपरम् आभीयम् असिद्धं भवति। तन्नाम इदं यत् कार्यं वर्तते इदं प्रति इदं कार्यम् असिद्धम्। असिद्धं नाम नास्ति इत्येव अवगन्तव्यम्। असिद्धवत् अधुना सूत्रं पश्यामः। असिद्धवत् इति अव्ययं वतु प्रत्ययः, वति प्रत्ययः। तेन तुल्यं क्रिया चेद्वतिः इति वति प्रत्ययः। अत्र आभात् आभादिति भिन्ने पदे न समानपदम्। आभात् भादिति पंचम्यन्तम्। आ इत्यपि अव्ययम्। आङ् इत्यस्ति। आङ् इति कश्चन निपातः। आङ् इति कश्चन निपातः। निपातः नाम किम्? निपातः नाम किम्? तत्र प्राग्रीश्वरान्निपाताः इति तत्र कानिचन केचन शब्दाः उक्ताः वर्तन्ते।
चादयः प्रादयः एतेषां सर्वेषामपि निपातसंज्ञा वर्तते। तत्र प्रादयः वर्तन्ते, प्रादीनामपि निपातसंज्ञा अस्ति। प्रादयोपि निपाताः, प्रादयः इति सूत्रं वर्तते। प्र परा अप सम् एतेषां सर्वेषां निपातसंज्ञा अस्ति। तत्रैव आङ् इत्यप्यस्ति, वि आङ् नि इति आङ् इत्यप्यस्ति। अत्र ङकारः इत्, आङ् इत्यस्य नैके अर्थाः सन्ति। आङ् इत्यस्य निपातस्य नैके अर्थाः सन्ति। तत्र कश्चन अर्थः वर्तते मर्यादा इति, मर्यादा इति। कश्चन अन्योप्यर्थः अस्ति अभिविधिः इति, अभिविधिः इति। अत्र मर्यादा अभिविधिः एतयोः द्वयोः भेदः कः? इन्क्लूसिव् एक्स्क्लूसिव्। मर्यादा नाम एक्स्क्लूसिव्, आसमुद्रं आसमुद्रात् भारतभूमिः इति चेत् तत्र मर्यादा भवति। समुद्रः अपि न परिगण्यते भूमौ। आसमुद्रादिति चेत् मर्यादा भवति। हिमालयात् भारतभूमिः तत्र किं भवेत्? तत्र अभिविधिर्भवेत्। हिमालयोऽपि भारतभूमावेव अन्तर्भवति, अभिविधिः। समुद्रात् भारतभूमिः इत्यत्र मर्यादा भवति। हिमालयात् भारतभूमिरित्यत्र अभिविधिर्भवति। हिमालयोऽपि भारतभूमिः एव इति अभिविधिः। अत्र अभिविधिः स्वीकार्य। अभिविधिः इत्ययम् अर्थः स्वीकार्यः। आभात् नाम भस्य इत्यधिकारं यावत्, नाम भस्य इत्यधिकारम् अपि अन्तर्भूत्वा, अन्तर्भूय इति। भस्य इत्यधिकारं विहाय तस्मात् पूर्वम् इति न, तथा चेत् मर्यादा भवति। भस्य इति अधिकारम् अपि स्वीकृत्य। आभात् अत्र आङ् इत्यस्य योगे पंचमी विभक्तिः विहिता वर्तते। आङ् इत्यस्य योगे पंचमी विभक्तिर्भवति। तस्मात् आभात् इति पंचमी विभक्तिः। आभात् नाम भ इत्यधिकारं यावत्, भ इत्यधिकारम् अपि मिलित्वा। भात नंबर 6422 भात अत्र, अत्र नाम समानाश्रये एकस्मिन् कार्ये कर्तव्ये सति अन्यत् कार्यम् असिद्धवद् भवति।
आभात् इतः आरभ्य भ इत्यस्य अधिकारावधिं यावत् अत्र नाम समानाश्रये इत्यर्थः। समानाश्रये एकस्मिन् कार्ये कर्तव्ये सति यदा एकं कार्यं करणीयं वर्तते तदा तं प्रति न तत् कार्यं प्रति अन्यत् कार्यम् असिद्धं भवति। असिद्धवत् भवति, असिद्धं न भवति, असिद्धवत् भवति। तत्कार्यं तथैव तिष्ठति, किन्तु तत्कार्यं प्रति एकस्मिन् कार्यं प्रति अन्यत् असिद्धवत् भवति। तन्नाम पूर्वं कार्यम् आश्रित्य अपरं कार्यं न भवति। असिद्धवदत्राभात् असिद्धवत् अत्र आभात् इति चत्वारि पदानि वर्तन्ते सूत्रे। सूत्रे कति पदानि वर्तन्ते इति वक्तव्यं। सूत्रे 4 पदानि वर्तन्ते। असिद्धवत् अत्र आभात् इति। केचन 3 पदानि वर्तन्ते इति चिन्तयेयुः। तस्मात् स्पष्टतायै यथा पूर्वम् अस्माभिर्दृष्टम् अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपो झलिकिङिति। अत्र कति पदानि वर्तन्ते वदतु। कति पदानि वर्तन्ते? बृहत् एकपदम् इति न वक्तव्यम्। अनुदात्तोपदेशवनतितनोत्यादीनाम् इति एकं पदम्, अनुनासिक इत्येकं पदम्। तत्र यद् मया लिखितं तत् पश्यतु, पुस्तके पश्यतु। अनुदात्तोपदेशवनतितनोत्यादीनाम् इत्येकं पदम्, अनुनासिक इति लुप्तविभक्तिकमेकं पदं वर्तते तत्र। अनुनासिक इति लोपः इत्यपरं झलि किङिति इति 5 पदानि वर्तन्ते। पुस्तके लिखितं वा यद् मया फलके लिखितं तत् पुस्तके वा मस्तके वा क्वचित् लिखितं लिखतु। असिद्धवत् अत्र आभादिति 4 पदानि वर्तन्ते। इत ऊर्ध्वम् आपादसमाप्तेः आभीयम्। इतः ऊर्ध्वम्, इतः ऊर्ध्वं नाम इदं सूत्रम् अस्मात् सूत्राद् आरभ्य इत्यर्थः। अस्मात् सूत्राद् आरभ्य इतः ऊर्ध्वम्, एतस्मात् सूत्राद् ऊर्ध्वम् आपादसमाप्तेः, पादसमाप्तिं यावत्। पादसमाप्तिं यावदिति कथम् अवगम्यते न इति चेत् तत्र आभादित्यस्ति, तस्मादेव पादसमाप्तिं यावदित्यवगम्यते। भस्य इत्यधिकारस्य समाप्तिं यावत् इति। आभीयम्, एतत् सर्वम् आभीयम् इति कथ्यते। एतैः सूत्रैः इतः ऊर्ध्वं पादसमाप्तिं यावत् यानि सूत्राणि वर्तन्ते तैः सूत्रैः यानि कार्याण्युपदिष्टानि तानि आभीयम् इति कथ्यन्ते। समानाश्रये तस्मिन् कर्तव्ये,
समानाश्रये आभीये कर्तव्ये, तस्मिन् नाम आभीये, समानाश्रये आभीये कर्तव्ये सति तत् तत् नाम आभीयं, समानाश्रयम् आभीयम् असिद्धं भवति। असिद्धं नाम असिद्धवत् भवति इत्यर्थः। दृष्टान्तेन इतोपि स्पष्टी भविष्यति। हन्तेर्जह नंबर संख्या 36 आभीयम हन्तेर्जह अत्र ज हि आभीयम अनेन सूत्रेण यत् कार्यं विहितं तदाभीयम् तन्नाम ज आदेशः आभीयम्। जकारादे ज आदेशः हन् इत्यस्य स्थाने ज इत्यस्य यः आदेशो वर्तते तत् आभीयम्। अधुना अतो हेहे संख्या 64 अतो हेहे 105 इदमपि आभीयम्। इदमप्याभीयम्। अत्र उभयोः अपि आभीययोः आश्रयः समानः। अस्याप्याभीयस्य आश्रयः हि हन्तेः जः हौ परे इत्यस्ति। आश्रयः नाम निमित्तम् इत्यर्थः। अस्यापि निमित्तं हि इति इत्येतम् आश्रित्य इदं सूत्रं प्रवर्तते। अस्याप्याश्रयः समानः एव हे इत्यस्ति। हि इति अस्याप्याश्रयः। उभयोरप्याश्रयः हि इत्ययमेव। तस्मादुभावपि कार्यौ उभे अपि कार्ये समानाश्रये भवतः। हन्तेर्जकारादेशः हेः लुक् उभे अपि समानाश्रये कार्ये भवतः। उभे अपि आभीये कार्ये उभे अपि समानाश्रये। तस्मात् अत्र अधुना इदं कार्यं करणीयमस्त्यस्माभिः। अतो हेः इति हि इत्यस्य लुक् करणीयं वर्तते। इदं कार्यम् अस्माभिरधुना करणीयं वर्तते। यदा इदं कार्यं करणीयं वर्तते तदा एतत् प्रति इदं कार्यम् असिद्धवत् भवति। यदा इदं कार्यं करणीयम् इति चिन्तयामः तदा इदम् असिद्धमस्ति। न पूर्वं परमिति नास्ति। अत्र विप्रतिषेधे परं कार्यम् एवं नास्ति। यत् कार्यम् अष्टाध्याय्यां पूर्वं वर्तते तथा नास्ति। यद् अस्माभिः पूर्वं कृतं तावदेव पर्याप्तम्। इदं कार्यम् असिद्धं तन्नाम ज इत्यस्य आदेशः अनेन कार्येण न दृश्यते, असिद्धं भवति। इदं कार्यं प्रति हन् इत्येव अस्ति, तस्मात् कार्यं न भवितुमर्हति। अतो हेः इत्येव खलु। अत्र हन् धातोः अकारान्तत्वं नास्ति। अकारान्तत्वाभावात् अतो हेः इति हि इत्यस्य लोपः अपि न भवति। अवगतं खलु? तस्मात् असिद्धवदत्राभात् इति
अत्र अतो हेः इति हि इत्यस्य लोपः प्राप्तः, हि इत्यस्य लुक् प्राप्तः, किन्तु असिद्धवदत्राभात् इति हन्तेर्जकारादेशस्य हन्तेर्जादेशस्य असिद्धवत्वात् असिद्धत्वात् असिद्धत्वात् हेः लुक् न भवति। तस्मात् जहि इति रूपम्। जहि शत्रुं महाबाहो कामरूपं दुरासदम्। जहि हतं हत, जहि हतं हत मध्यमपुरुषे रूपाणि। उत्तमपुरुषे आडुत्तमस्य पिच्च इति आट् आगमो भवेत्। मेर्निः इति मी इत्यस्य नि आदेशः हनानि इति भवेत्। हनानि हनाम, हनानि हनाव हनाम। हन्तु हतात् हतां घ्नन्तु। जहि हतात्, तत्रापि हतादित्यस्ति। जहि हतात् यदि आशिषि वर्तते तर्हि विकल्पेन तातङ् आदेशः हि इत्यस्य स्थानेपि विकल्पेन तातङ् आदेशो भवति। तस्मात् जहि हतात् हतं हत, हनानि हनाव हनाम। हनानि हनाव हनाम एतेषां सिद्धिः कथं भवति इति गृहे एव कर्तुं शक्यते। नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।